ॐ नमस्ते शिवाय, कुलाराध्या कुलेश्वरी कुलसंरक्षिणी माता कौलिकज्ञानप्रकाशिनी वन्दे श्रीकुलपूज्या त्वा कुलाम्बा कुलरक्षिणी वेदमाता जगन्माता लोकमाता हि आदिशक्ति आदिशक्ती समुद्भूता त्वया हि कुलस्वामिनी स्वामिनी विश्ववन्द्याम् महाभोराम् प्राहि माश्चरणागतः त्रैलोक्य हृदयम् शोभे देवी त्वम् परमेश्वरी भक्तानुग्रहकारिणी कुलदेवी नमो स्तु ते महादेव बालानां हितकारिणी कुलवृद्धिकरी माता मां शरणागतम् चिदग्निमण्डलसम्भूता राजवै भवतारिणी प्रकटितां सुरेशानि वन्दे त्वां कुलगौरवादीये कुले जातः त्वामेव शरणं गतः त्वत्सलोहम् आद्ये त्वं रक्ष रक्षाधुना पुत्रम् देहि हरम् देहि साम्राज्यम् प्रदेहि मे सर्वदास्माकम् कुले भूया मङ्गलादुशाशरम् कुलाष्टकमिदम् पुण्यम् नित्यम् यः सुकृती पठे तस्य कुले जातः प्रसन्नाकुलेश्वरी कुलदेवीस्तोत्रमिदं सुपुण्यं ललितम् तथा अर्पयामि भवद्भक्त्या त्राहि मा शिवगेहिनी श्रीकुलदेव्यार्पणमस्तु